हरिः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतमृद्भावो भूतात्मा भूतभावनः पूतात्मा परमात्मा चामुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेताप्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वक्षर्वशिवस्तानुर्भूतादिनिधिरव्ययः सम्भवो भावनो बर्ता प्रभवः प्रभुरीश्वरः स्वयंभूशम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिदनो धातापितः ता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोमरप्रभुः विश्वकर्मा मनस्त्वष्टास्तविष्टस्तविरोध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षःप्रदर्तनः प्रभूतस्त्रिककुब्धा मा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी भी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेताप्रजाभवः व्यालः व्यालक्प्रत्ययः सर्वदर्शनः अजक् सर्वेश्वरक्सिद्धःसिद्धिसर्वादिरच्युतः कृषकपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमनः सत्यः समात्मा समितः समः अमोघः काक्षो वृषकर्मा वृषाकृतिः रुद्रो ब्रहुशिरा बभ्रुविश्वयो निःशुचिस्रवाः अमृतः शाश्वतस्तानुवरारोहो महातपः महातपाः सर्वः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित् कविः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्दंश्चचतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगो विजयो जयता विश्वयोनिःपुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः सुचिरूर्झितः अतीन्द्रिक्संग्रहः सर्गो द्रुतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशबभुश्रीमान् अमेयात्मा महादृदृक् महेश्व्याशो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धक्सुरानन्दो गोविन्दो गोविदाम्पतिः मरिचिद्दमनोहंसक् हंसकसुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहासन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनस्याश्रा विश्रुतात्मा सुरारिः गुरुगुरुतमो धामा सत्यः सत्यपराक्रमः निमिषो निमिष स्रग्विवाचस्पतिरुदारधिः अग्रा निर्घामणि श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षाः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः सप्रमर्तनः आसंवर्तको वह्निरणिलो धरणीधरः सुप्रसादकप्रसन्नात्मा विश्व विश्वभृग्विभुः सत्कर्ता सत्कृतः साधुजिह्नुर्नारायणो नरः असङ्केयो प्रमेयात्मा विशिष्टा शिष्टकृच्युचिः सिद्धार्ता सिद्धसङ्कल्पा सिद्धिदक्सिद्धिसाधनः वृषा हि वृषभो विष्णुवृषपर्वा वृषोदरः वर्धनो वर्धमानच्चा विविक्तस्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपासिपि विष्टा प्रकाशनः ओजस्तेजोद्युतिदरः प्रकाशात्मा प्रतापनः अमृतां शुद्भवो भानुः शशिबिन्दुः सुरेश्वरः औषधं च कस्येतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः क्रामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद् युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपच्च सहस्रजितनन्दजेत, इष्टो विशिष्टशिष्टेष्ठः शिखण्डीनहुशोरुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वाशवानुजः आपान्नदिरधिष्ठान अप्रमत्तः प्रतिष्ठितः स्कन्धस्कन्धधरो दुर्यो वारदो वायुवाहनः वासुदेवो बृहद्भाणुरादिदेवः पुरुन्दरः अशोकस्तारणनस्तारः शूरः शौरिर्जनेश्वरः अनुकूलस्य तावर्तः पद्मीपद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महर्दिः बुद्धो रुद्धात्मा महोक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्ष्मणलक्ष्मण्यो लक्ष्मीवान् विक्षरो रोहितो मार्गो हेतुर्धामोदरः सहः महीधरो महाभोगो वेगवानमिताशनः उद्भवक्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परद्दिः परमस्पष्ट परमसृष्टः तुष्टपुष्टसुभेक्षणः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परद्दिः परमस्पष्टतुष्टपुष्टसुभेक्षणः रामो विरामो विरजो मार्गो नेयोनयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृदुः हिरण्यगर्भक्षत्रज्ञो व्याप्तो वायुरदोक्षजः ऋतुः सुदर्शनकालः परमेष्टिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः